श्री शिवपुराण महात्म्य अथ प्रथमोऽध्यायः। हि सूत महाप्राज्ञ शौनकुवाच। हि सूत महाप्राज्ञ सर्वसिद्धान्तवित् प्रभो आख्याहि मे कथासारं पुराणानां विशेषतः। सदाचारस्य सद्भक्तिर्विवेको वर्धते कथं सविकारनिरासश्च सज्जनैः क्रियते कथं जीवाश्चासुरतां प्राप्ताः प्रायो घोरे कलाविः। तस्य संशोधने किं हि विद्यते परमायनं यदस्ति वस्तु परमं श्रेयसां श्रेय उत्तमं पावनं पावनानां च साधनं तद्वदाधुना। येन तत्साधनेनाशु शुद्ध्यत्तात्मा विशेषतः शिवप्राप्तिर्भवेत्तात् सदा निर्मलचेतसः। सूत उवाच। धन्यस्तं मुनिशार्दूल श्रवणप्रीतिलालसः अतो विचार्य सुधिया वच्मि शास्त्रं महोत्तमं सर्वसिद्धान्तनिष्पन्नं भक्त्यादिकविवर्धनं शिवतोषकरं दिव्यं शृणु वत्सरसायनं। कालव्यालमहात्रास विध्वंसशङ्करमुत्तमं शैवं पुराणं परमं शिवे नोक्तं पुरा मुने। सनत्कुमारस्य मुनिरुपदेशात् परादरात् व्यासेनोक्तं तु संक्षेपात् कलिजानां हिताय च। एतस्मात् परं किञ्चित् पुराणाच्छैव तो मुने न विद्यते मनः शुद्ध्यै कलिजानां विशेषतः। जन्मान्तरे भवेत् पुण्यं महत्यस्य सुधीमतः तस्य प्रीतिर्भवेत् तत्र महाभाग्यवतो मुने। एतच्छिवपुराणं हि परमं शास्त्रमुत्तमं शिवरूपं चितौ ज्ञेयं सेवनीयं च सर्वदा। पठनाच्छ्रवणादस्य भक्तिमान्नरसत्तमः सद्यः शिवपदप्राप्तिं लभते सर्वसाधनात्। तस्मात् सर्वप्रयत्नेन काङ्क्षितं पठनं नभिः तथास्य श्रवणं प्रेम्णा सर्वकामफलप्रदं। पुराणश्रवणाच्छम्भोर्निष्पापो जायते नरः भुक्त्वा भोगान् सविपुलान् शिवलोकं वाप्नुयात्। राजसूयेन यत् पुण्यम् अग्निष्टोमसतेन च तत्पुण्यं लभते शम्भोः कथाश्रवणमात्रतः। ये शृण्वन्ति मुने शैवं पुराणं शास्त्रमुत्तमं ते मनुष्या न मन्तव्या रुद्रा एव न संशयः। शृण्वतां तत्पुराणं हि तथा कीर्त्यतां च तत् पादाम्बुजरजांसेव तीर्थानि मुनयो विदुः। गन्तुनिःश्रेयसं स्थानं ये वाञ्छन्ति देहिनः
शैवं पुराणममलं भक्त्या शृण्वन्तु ते सदा। सदा श्रोतुं यच्छक्तो भवेत् स मुनिसत्तम। नियतात्मा प्रतिदिनं शृणुयाद्वा मुहूर्तकम्। यदि प्रतिदिनं श्रोतुमशक्तो मानवो भवेत्, पुण्यमासादिषु मुने शृणुयाच्छिव पुराणकम्। मुहूर्तं वा तदर्थं वा तदर्धं त्वाचणं च वा। ये शृण्वन्ति पुराणं तन्न तेषां दुर्गतिर्भवेत्। तत्पुराणं च शृण्वानः पुरुषो यो मुनीश्वर स निस्तरति संसारं दग्धा कर्ममहाटवीम्। यत्पुण्यं सर्वदानेषु सर्वयज्ञेषु वा मुने शम्भो पुराणश्रवणात् तत्फलं निश्चलं भवेत्। विशेषतः कलौ शैव पुराणश्रवणाद्रते परो धर्मो न पुंसा हि मुक्तिसाधनकृन्मुने। पुराणश्रवणं शम्भोर्नाम संकीर्तनं तथा कल्पद्रुमफलं सम्यकं मनुष्याणां न संशयः। कलौ दुर्मेधसां पुंसां धर्माचारोज्झितात्मनां हिताय विदग्धे शम्भुः पुराणाख्यसुधारसम्। एको अजरामरः स्याद्वै पिबन्नेवामृतं पुमान्। शम्भोः कथामृतं कुर्यात् कुलमेवाजरामरम्। सदा सेव्या सदा सेव्या सदा सेव्या विशेषतः। एतच्छिवपुराणस्य कथा परमपावनी। एतच्छिवपुराणस्य कथा श्रवणमात्रतः किं ब्रवीमि फलं तस्य शिवश्चित्तं समाश्रयेत्। चतुर्विंशतिसहस्रो ग्रन्थोऽयं सप्तसंहितः। भक्तित्रिकसु सम्पूर्णः शृणुयात्तं परादरात्। विद्वेषरसंहिताद्या द्वितीया रुद्रसंहिता। तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका। पञ्चम्युमा संहितोक्ता षष्ठी कैलाससंहिता। सप्तमी वायवीयाख्या सप्तैवं संहिता इह। ससप्तसहितं दिव्यं पुराणं शिवसंज्ञकम्। वरीवर्ति ब्रह्मतुल्यं सर्वोपरि गतिप्रदम्। एतच्छिवपुराणं हि सप्तसंहितमादरात्। परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते। पुमान् ज्ञानतस्तावत् भ्रमते अस्मिन् भवे मुने। यावत् कर्णगतं नास्ति पुराणं सैवमुत्तमम्। किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहे। शैवं पुराणमेकं हि मुक्तिदानेन गर्जति। एतच्छिवपुराणस्य कथा भवति यद्गृहे। तीर्थभूतं हि तद्गेहं वसतां पापनाशनम्।
अश्वमेधसहस्राणि वाजपेयशतानि च कलाशिवपुराणस्य नार्हन्ति खलु षोडशीम् तावच्च प्रोच्यते पापी पापकृन्मुनिषत्तमम् यावच्छिवपुराणं हि न शृणोति सुभक्तितः गङ्गाद्याः पुण्यनद्यश्च सप्तपुर्यो गया तथा एवच्छिवपुराणस्य समतां यान्ति न क्वचित् नित्यं शिवपुराणस्य श्लोकार्धमेव च स्वमुखेन पठेत् भक्त्या यतीक्षेत परमां गतिम् एतच्छिवपुराणं यो वाचयेतर्थतो अनिशम् पठेद्वा प्रीतितो नित्यं स पुण्यात्मा न संशयः अन्तकाले हि यश्चैनं शृणुयात् भक्तितः सुधी सुप्रसन्नो महेशानस्तस्मै यच्छति सम्पदम् एतच्छिवपुराणं यः पूजे नित्यमादरात् स भुक्तेहाखिलान् कामानन्ते शिवपदं लभेत् एतच्छिवपुराणस्य नित्यमतन्द्रितः पट्टवस्त्रादिना सम्यक् सत्कारं स सुखी सदा शैवं पुराणममलं शैव सर्वस्वमादरात् सेवनीयं प्रयत्नेन परत्रेह सुखेप्सुना चतुर्वर्गप्रदं शैवं पुराणममलं परम् श्रोतव्यं सर्वदा प्रीत्या पठितव्यं विशेषतः वेदेतिहासशास्त्रेषु परं श्रेयस्करं महत् शैवं पुराणं विज्ञेयं सर्वथा हि मुमुक्षुभिः शैवं पुराणमिदमात्मवेदां वरिष्ठं सेव्यं सदा परमवस्तुसता समर्च्यम् तापत्रयाभिशमनं सुखदं सदैव प्राणप्रियं विधि हरीशमुखामराणाम् वन्दे शिवपुराणं हि सर्वदाहं प्रसन्नधीः शिवः प्रसन्नतां यायात् दद्यात् स्वपदयोरतिम् इत्श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये तन्महिमवर्णनं नाम प्रथमोऽध्यायः।